अथ ज्ञानप्रकाशस्थलम् मुख्यार्थे सम्भवे जाते मुख्यार्थे सम्भवे लक्षणायोगसंश्रयात् लक्षणायोगसंश्रयात् तद् ज्ञानयोजनं यत् तज्ज्ञानयोजनं यत् उक्तं उक्तम् उक्तं प्रकाशनम् उक्तम् ज्ञान मुक्तस्य ज्ञानसम्बन्धो मुक्तस्य ज्ञानसम्बन्धो नेयाभावः भावतः उपाधि सहितम् ज्ञानम् उपाधि सहितम् ज्ञानम् न भेदमतिवर्तते न भेदमति वर्तते ज्ञानमित्युच्यते वर्त सद्भिः ज्ञानमिति ुच्यते सभिः परिच्छेदोऽपि वस्तुनः परिच्छेदोऽपि वस्तुनः परात्मन्यपरिच्छेदे परात्मन्यपरिच्छेदे कुतो ज्ञानस्य सम्भवः कुतो ज्ञानस्य सम्भवः ज्ञानस्य विषये तत्त्वे ज्ञानस्य विषये तत्त्वे शिवा केचित् सुखात्मनि शिवा केचित् सुखात्मनि आत्मैकत्वानुसन्धानम् आत्मैकत्वानुसन्धानम् ज्ञानमित्युच्यते बुधैः ज्ञानमित्युच्यते बुधैः अपरिच्छिन्नमानन्दम् अपरिच्छिन्नमानन्दम् सत्ताकारं जगन्मयम् सत्ताकारं जगन्मयम् ब्रह्मेति लक्षणं ज्ञानम् ब्रह्मेति लक्षणं ज्ञानम् <laughs> ब्रह्म ज्ञानमि होच्यते ब्रह्म ज्ञानमि ब्रह्म ज्ञाने समुत्पन्ने ब्रह्म ज्ञाने सर्वं संविन्मयं भाति सर्वं संविन्मयं भाति तदन्यनैव दृश्यते तदन्यनैव दृश्यते तस्मादद्वैतविज्ञानम् तस्मादद्वैतविज्ञानम् अपवर्गस्य कारणम् अपवर्गस्य कारणम् भावयन् सततं योगी भावयन् सततं योगी संसारेण न लिप्यते संसारेण न लिप्यते नित्ये निर्मलसत्त्वयोगिषु परे निर्वासने निष्कले नित्ये निर्मलसत्वयोगिषु परे निर्वासने निष्कले सर्वातीतपदे चराचरमये सत् त्मनि ज्योतिषी सर्वातीतपदे चराचरमहे सत्तात्मनि ज्योतिषी संविद्व्योम्नि निशिवे विलीन हृदयस्तद्भेद ख्यतः संविद्योनि शिवे विलीन हृदयस्तब्धेन वै मुख्यतः साक्षात् सर्वगतो विभाति विगलद्विश्व स्वयं संयमी साक्षात् सर्वगतो विभाति विगलद्विश्वः स्वयम् संयमी इति ज्ञानप्रकाशस्थलम् ॐ तत्सदिति ॐ तत्सदिति श्रीशिवगीतेषु श्रीशिवगीतेषु सिद्धान्तागमेषु सिद्धान्तागमेषु शिवाद्वैतविद्यायाम् शिवाद्वैतविद्यायाम् शिवयोगशास्त्रे शिवयोगशास्त्रे संवादे श्री संवादे वीरशैव धर्म निर्णये वीरशैव धर्म निर्णये शिवाचार्य श्री विरचिते श्रीशिवयोगी शिवाचार्य विरचिते श्रीसिद्धान्तशिखामणौ श्रीसिद्धान्तशिखामण

दीक्षापालोदकस्थलादि दी। द्वादशविधस्थल प्रसङ्गो नाम द्वादशविधस्थल प्रसङ्गो नाम एकोनविंशतितम